चते हस्तैकवापराधा भुक्वोपा विजयन्तनो ओम त्रयम्बकाय प्रिये महादेवेभ्यः असोनां पतये नमो नमः शक्तिञ्जराय गुरुपदीनां पतये नमो नमो वरुणाय व्याजिनेनां पतये नमो नमो हरिवीराय वेदिनिष्ठानां पतये नमो नमो हस्तेदैवनां पतये नमो नमो रुद्राय राहिणे चेत्राणां पतये नमो नमः स्रोताय हन्तैवनां पतये नमो नमो रोहिताय स्तवते उच्चारां पतये नमो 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 गिरिचराय गुरुचानां पतये नमो नमः इदुद्धोरनिवृष्टो नमो नमः आदम्बनेभ्यः प्रदानविष्टो नमो नमः आयचभ्यो विशिष्टविष्टो नमो नमो अगस्येभ्यो गतविष्टो नमो नमो प्रातेभ्यो प्रातविष्टो नमो नमो गणेभ्यो गणपतिविष्टो नमो नमो विरूपेभ्यो विष्णुरूपेभ्यो नमो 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 महद्भ्यो चित्रविष्टो नमो नमो सर्वाय च बलपतये च नमो नीलग्रीवाय च श्रीगन्धाय च नमः कमलजने च प्रत्येताय च यमसात्मा च सुवेदामकृष्णाय च शिवविष्णाय च नमो दुष्टमाय च कर्मजे च नमस्वाय च वामनाय च नमो ग्रहते च वर्गीये च नमो बुद्धाय च सम्प्रजे च नमग्र्याय च परमाय च नमः आश्वये च जिवाय च नमः सिद्ध्याय च सिद्ध्याय च नूर्याय च मजिराय च नमः स्फोत्याय जित्याय च नमस्किन्याय च विज्ञाय च नमस्तोमाय च सर्वाय च नमजाम्याय च शेम्याय च नमो उर्वज्याय च कल्याय च नमः सुलोक्याय च वसन्त्याय च नमो अन्त्याय च गच्छाय च नमस्तवाय च सर्वाय च महासुखेनाय च सुरभाय च मसूराय च वलिञ्च नमो रुणे च वरुणे च नमो रुणे च कमलचिने च नमः सुक्ताय सुक्तेनाय च दुभ्याय च नन्याय च नमस्तवे च वृषाय च नमो दूताय च वृषाय च मे तिष्ठ च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पंचदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पंचविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च मे यज्ञेन कल्पन्तां मङ्गलं कौशलेन्द्राय महनीय गुणात्तये चक्रवर्तीतनूजायां सार्वभौमाय मङ्गलं कर्पूरगौरं करुणावतारं संसारसारं प्रतिकेन्द्रहारं सदा वसन्तं हृदयारविन्दे ॐ भवानी दैवन्नमामि अन्दारमालां सुदालकाय कपालमालां निश्चेकनाय सुरार्चितलिङ्गं निरमलभासितशोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवमुनिप्रवरा ॐ मयो भवाय नमः ॐ पिनाकिने नमः ॐ शशिशेखराय नमः वामनाय नमः सांघ सपरिवार श्री सांब सदाशिवाय नमः।